नामिने गौरकेशे नमः। नमस्ते तुहलग्राम, नमस्ते मुसलायुध, नमस्ते रेवतीकांत, नमस्ते भक्तवत्सल, नमस्ते बलिनाम श्रेष्ठ, नमस्ते धरणीधर, प्रलंबारे नमस्ते तु, त्राहि मां कृष्ण पूर्वज। भुजे सव्य वेणुं शिरसि, शिखि पिच्छं कटितटे, दोकुलं नेत्रान्ते सहचरि, कटाक्षं च विदधते। सदा श्रीमद्वृन्दावनवसति लीला परिचयो, जगन्नाथ स्वामी नयन पथगामी भवतु मे। हे कृष्ण करुणा सिंधु दीनबंधु जगतपते, गोपेश गोपिका कांत राधा कांत नमस्तुते। तप्त कांचन गौरांगी राधे वृंदावनेश्वरी, वृषभानुसुते देवी प्रणमामि हरिप्रिये। वृंदाय तुलसी देव्यै प्रियाय केशवस्य च, विष्णु भक्ति प्रदे देवी सत्यव्रती नमो नमः। अत्र भारतीय संस्कृतौ नैकः उत्सवाः काले काले आयोजयन्ते। तत्र च संस्कृतस्य अतीव महान् समस्त संस्कृतेर उपासकेभ्यः अतीव प्रियतमः उत्सवो वर्तते संस्कृतं दिवसः, अनेन संस्कृतं सप्ताहनैवः। सत्यम अयं संस्कृतः सप्ताहे संस्कृतः दिवसे एव संस्कृत सप्ताह रूपेण अपि बोध्यते। 7 दिनानि यावत् जनाः संस्कृतं हर्षोल्लासेन प्रसारयन्ति, संस्कृत कार्यक्रमान् आयोजयन्ति। तस्मादेव अस्य नाम संस्कृत सप्ताहः अपि वर्तते। संस्कृतस्य परमोत्सवः संस्कृत दिवसः श्रावण मासस्य अस्य पूर्णिमा तिथौ अपि च भवति। श्रावण मासो हि हिंदू धर्मानुसारेण अत्यंतः पवित्र मासो वर्तते। तस्मिन् एव मासे प्राचीन कालात् एव
गुरुकुलीय अध्ययन परंपरा वर्तन उपनयन संस्कार आदि परंपरा काम कर्जेण अपि च अनुष्ठीयते है। तस्मिन् परम पवित्र मासे च पूर्णिमा तिथौ संस्कृत दिवसः अपि आचार्यते। अस्मिन् वर्तमानेन मासेन परम विशेषेण अयम् उत्सवः सप्ताह दिनानि यावत् भवति। तस्मात् अत्र दिवसे अहम संस्कृत भाषणेव एवं श्री ब्रह्म संहितायां श्री जीव गोस्वामी पाद टीकानां कथयिष्यामि च। असमर्थो भवति अपि च, परन्तु तत्कृपानैव अवश्य कुर्वर्तते। श्री कृष्ण रूप महिमा मम चित्ते अपि च महीयताम् अस्य प्रसादात् कर्तुम् अकर्तुम् इच्छामि इति संहितायां च दुर्जनापि युक्तार्थं सुविचारात् उपस्मृतिः विचारेतु मनमात्र स्वाद ऋषीणां च ऋषिर्यतिः अद्य अपि अध्यवसायत् सत्कृतेन संजतेन संहितां च तथापि असौ अध्यायः सूत्ररूपेण त्वं वर्तते। केन च अपि सर्वांगीनं गतः समर्थो भवति। श्रीमद्भागवत संहितायां सु एव दृष्टं यत् सृष्टं ऋषिभिः बुद्धिभिः तदेव मात्रं परामृष्टं ततो हृष्टं मनो मम च तत्तत्कार्येण सिद्ध्यर्थं भवति इत्येतत् कृपा पर्यवसेन यद् यत् श्रीकृष्ण संदर्भे च अपि विस्तारयति निरूपितम् अत्र तत्र पुनरागमष्यति व्याख्यातुं स्वर्षते मया चह वर्तते इति श्रीजीव रूपपादेन कथयिष्यति। सो अत्र संस्कृत सप्ताह दिवसे च अपि भारतीय संस्कृतेर प्रायशः जना एव संस्कृत भाषणेव वर्तते इति कार्यक्रमेण अत्र दिवसे अहम संस्कृत भाषायां सम्यक् किंचित कथयिष्यामि च अपि। अथ श्रीमद्भागवत उक्तम् एति चांस कलह वंशः कृष्णस्तु भगवान् स्वयं इति तदेव तावत् प्रथममाह ईश्वरम् इति ही। अत्र कृष्ण इत्येव विशेष्यं तद्नाम एव कृष्णावतारोत्सवः। कृष्ण अवतारोत्सवः इत्यादौ श्री सुखदेव महाजनादि वाक्येन प्रसिद्धया कि कृष्णाय वासुदेवाय हरये परमात्मने प्रणत क्लेशनाशाय गोविंदाय नमो नमः। अन्यत्र इति वर्तते कृष्णाय वासुदेवाय देवकी नंदनाय च नंद गोपकुमाराय श्री कृष्णाय वयं नमः। सो इत्यादि साम उपनिषदादि वाक्येन च प्रथमं प्रतीयत्वेन तत् नाम वर्ण रूप लीलादि
कृतेन गर्गेण प्रथमम उद्दिष्टेन च मंत्रम अधिकृत्यम पयसा कुंभम पूरयति च श्री नारद शुकध्वज संवादे श्रीमद् भगवत उक्तो कि नानमा मुख्य तमम नाम कृष्णाख्यम में परम तप इति ही। अतएव ब्रह्मांड पुराणोक्तम कृष्ण अष्टोत्तर शत नाम क्रमेण च शतनाम स्तोत्रे सहस्रनाम स्तोत्रे पुण्यानाम निरावृत्याम तो यत फलम एकावृत्याः तो कृष्णस्य नामकं तत् प्रयच्छति ही इति अत्र श्रीकृष्णस्य उत्सवेन वक्तव्यम्। तद अग्रे गोविंद नामं शोष्यन्ते तत्खलु कृष्णत्वेन अपि तस्य गोविंद्रस्य वैशिष्ट्याय दर्शनाय एव कि तदेव रूढ़ि बलेन प्राधान्य तस्यैव ईश्वरः इत्यादीनि विशेषानि हि। अतः गुणद्वाराणि तदृश्यते यथा गर्ग संहितायां कि आसन वर्णास्त्रयो यस्य गृह्णतो अन्नुजुगम तनुः शुक्लो रक्त तथापीत इदानीं कृष्णतां गतः बहुनि सन्ति नामानि रूपाणि च सुतस्य मे सुतस्यते गुणकर्माणि रूपाणि तानि अहं वेद नो जनः। गर्गस्य उक्तेः कथयति हि अतः अस्य कृष्णत्वेन दृश्यमानस्य प्रतियुगं नानातनुः अवतारान् गृणतः प्रकाशयतः शुक्लादयोः वर्णास्त्रयः आसन् प्रकाशकम् अमुः वाचः सुसत्यादौ शुक्लादि अवतारः इदानीं साक्षात् अवतार रसमये कृष्णतां गतः एतस्मिन् नेव अविर्भूतः। अतएव कृष्णे वक्तृत्वात् सर्वकर्षत्वात् कृष्णेति मुख्य नामं तस्मात् अस्यैव तानि रूपाणि इत्याह बहुनीति तस्य क्रमेण कलिजुग अवताराय भगवान श्री चैतन्य महाप्रभु एव कथ्यते कि नान्मामकारि बहुधा निज सर्वशक्ति इति श्लोक मध्येन एव तत्कार्यं तत्शक्तिं तद्लीला समस्त एव अतिवर्तते हे। तानि तस्मात् अस्यैव रूपाणि रूपेत्यानि बहून् इति तत् अवताराः वर्तते। अन्येषां योगानाम् अन्येषां वर्णानाम् अन्येषां लीलाकरणामप तस्य अवताराः वर्तते। तदेव गुणद्वारः तन्नाम प्रधान सूचकस्य एव कृष्णस्य तन्नामः प्राधान्य लब्धे कृषिर् भूवाचकः शब्दो णश्च निवृत्तिवाचकः तयोर ऐक्यं परम ब्रह्म कृष्णम इति अभिधीयते। सो इति योगवृत्तित्वे अपि तस्यं तादृशत्वं लभ्यते न च इदं पद्यम अन्य परमः तद उपासना तंत्र गौतमीय तंत्रे अष्टादशाक्षर मंत्र रूपकः तत्र व्याख्यातयति कि मंत्र व्याख्यायां तत्तद एव तुल्यं पद्यं दृश्यते। कृषि शब्दस्य सत्तार्थे नश्च आनंद स्वरूपकः रूप सुख रूपो भवेद आत्मा
भवानंद मयस्ततः। तो इति श्लोक द्वयेन तस्मात् अयम अर्थः कि भवति अस्मात् सर्वे अर्थाः इति भू धावत्वार्थे उच्यते। भाव शब्द अभवत् स तत्र कर्षते एवार्थ। गौतमीय तंत्रे अभी शब्दायाम व्याख्यां कुरुते कि भू शब्दस्य सत्ताः वाचकत्वे अपि तत् तत् भावार्थः सत्वेन उच्यते। अस्यम् एकम् उदाहरणं दृश्यते कि घट घट शब्दस्य प्रतिपाद्यमानत्वेन सह समान अधिकारण्या संभायात् बुद्धित्वात् तावद् भेद उपचारः कार्यः तच्च आकर्षय अभिप्रायः। घटत्वं सत्तः घटत्वं सत्तः वाचकम् इत्युक्तेर् घटसत्त्वैव गम्यते न तु घटसत्तः न सामान्य सत्येति। अतः निवृत्तिः शब्देश्च आनन्दः वर्धते। निवृत्तिः आनन्दः तयोरैक्यं समान अधिकारण्यैव व्यक्तम्। यत् परं ब्रह्म सर्वहतोपि सर्वस्यापि बृहन्नं वस्तु तद् बृहत्तमं वस्तु एव च कृष्ण इति अभिधीयते इष्यते इति वा पाठः। किन्तु कृषेर आकर्षण मात्रत्वेन न शब्दस्य च प्रतिपाद्यमेन आनन्देन सह समान अधिकारण्येन आरम्भयति। केन केन तत् तद् हेतु उभयर उपचारः कार्यः भवति। तेन कार्येण तत् तद् आकर्ष प्रादुर्त्यम् आयुर्घृतम् इतिवत् आयुर्घृतम् इति बद्धतिः इति न्यायेन परब्रह्म शब्देन तत् अर्थस्य बृहत्वात् च परब्रह्म परमं विदुः इति विष्णु पुराणात् अथ कस्माद् उच्यते परं ब्रह्मति ब्रह्मयति इति श्रूयते अश्च एवः एवं उक्तं गौतमीय तंत्रे एव कृषि शब्दो हि शब्दार्थे नश्च स्वरूपकः सत्ता स्वानन्दयोर्योगात् तत् परं ब्रह्म च उच्यते इति भावः न किल अयम् अर्थः। अद्वय ब्रह्मवादिभिरिपि सत्त आनन्दयोर ऐक्यम तथा भक्तेन एव तत्सत्येन भगवान स्वरूपेण च बोधयन्ते इति। तस्मात् पार्थक्येन कि शाब्दिकेन भिन्नयत्वेन प्रतीतेः शब्देन प्रतीतेः सत्ता शब्देन चात्र सर्वेषां सतां प्रवृत्तिर हेतु यत् परमं सत् तत्तत् एव उच्यते है। अत्र श्रीमद्भागवतस्य प्रमाणं कुरुते कि सदैव सौम्यदम आग्रे आसीत् इति श्रुतिः वाक्यः। अभिन्नये अभिन्न अभिधेयत्वेन वृक्षः तरुः कथ्यते। केन कथ्यते इति वत् विशेषेण विशेषत्वाद् योग एकस्य वैयर्थ्याश्च। तत्र गौतमीय पद्यञ्चैव व्याख्येयं कि पूर्वार्धे सर्वकर्षण शक्ति विशिष्टः आनन्दात्मा कृष्ण इत्यर्थः। तत्तदुत्तरार्धे यस्मादेव सर्व आकर्षण सुख रूप असौ तस्मात् आत्मा जीवश्च तत्र सुख रूपो भवेत्। यह आत्मा आकर्षयति एव श्री कृष्ण नामेन सह आत्मा एव तत् सुख भवति।
इति भावः। सो अत्र हेतुः भावः प्रेमः तन्मया आनंदत्वात् वादी रीति चो उच्यते। तदेवं स्वरूप गुणाभ्याम परम बृहत्तमः सर्वाकर्षकः आनंदः कृष्ण शब्दश्च उवाच्य इति ज्ञेयम्। सच शब्दः श्री देवकी नंदनस्य च श्री यशोदानंदनस्य च एव रूढ़ भावः अस्यैव सर्वानंदकत्वं वासुदेव उपनिषदादि दृष्टम कि देवकी नंदनो निखिलम आनंदयेत कि आनंदो अत्रा अविकार अन्य सिद्धे है। देवकी नंदनः निखिल आनंदोत्वं भवति केन ततश्च असो शब्दो नान्यत्र संक्रमणीयः यथा भट्टः कि लब्धात्मिका सती रूढ़िर्भवेद योगापहारिणी कल्पनयातु लभन्ते नान्मानम योगवाधतः इति इति परब्रह्म त्वंच भागवते कि गूढ़ं परम ब्रह्म मानुष्य लिंगम। तत्र ब्रजवासिनाम आफिद प्रार्थयते है कि यत मित्र परमानंदम पूर्ण ब्रह्म सनातनम इति च विष्णु पुराण है कि यत्र अवतीर्णम कृष्णाख्यम परम ब्रह्म नराकृति गीतासु अपि च ब्राह्मणो हि प्रतिष्ठाः इति श्री गोपाल तापनेषु च यो असौ परम ब्रह्म गोपालः इति ही। अथ मूलम अनुसरामः यस्मात् एतात् दृक् कृष्ण शब्द वाच्य तस्मात् ईश्वरः सर्ववशयिताः। कृष्ण शब्द वाच्य तस्मात् ईश्वरः सर्ववशयिताः तद इदम उपलक्षितम बृहत् गौतमीय तंत्रे च कि कृष्ण शब्दस्य अर्थ अंतरेव अथवा कर्षयेत सर्वं जगत स्थावर जंगमम काल रूपेण भगवान स्तेनायम कृष्ण उच्यते स्तेनायम नंद नंदनम उच्यते तेनायम गोपीजन वल्लभाय उच्यते तेनायम श्री गोपीनाथाय उच्यते है इति कलयति नियमेन सर्वम इति हि कालः शब्दार्थः केन केन च तृतीयतम उद्देश्योद्भवस्य पूर्ण एव निर्णयः केन सूत्रेण निर्णयति कि स्वयं तो साम्यातिशयस्त्रादेशः स्वराज लक्ष्म्या समस्त काम बलिम हरत भी चिरलोकपाल ही किरीट कोड़ित तत्पाद पीठ इति हि गीतासु कि विष्टव्यहम इदम कृष्णम एकांस्थेन चितो जगत इति तापन्याम च अपि कि एको वशी सर्वगः कृष्ण इद्यक एको वशी सर्वगः कृष्ण इद्यः इति सु तस्माद् एतादृग् ईश्वर तस्माद् परमः परात् परमोत्कृष्टात् एव च मां लक्ष्मीः शक्तिरूपाः मां लक्ष्मीः शक्तयोः यस्मिन् तदुक्तं भागवते कि रेमे रमाभिर् निज कामं संप्लुतः इति अन्यत्र च कि नायं श्रियो अंगम त उपा तनितांतरन्ते प्रसादः
इत्यादि तत्राणि सुशुभे ताभिर भगवान देवकी सूतः इति च अत्रैव अग्रे वक्ष्यते श्रियः कान्तः कान्तः परम पुरुष इति तापन्यां च कृष्णो वै परम दैवतम् स इत्येन अन्येन शास्त्रेण दे प्रकाशयन्ते हे कि यस्मात् एतादृक् परमस्तस्मात् आदि ही च तद उक्तम सिद्धसमये अपि च कि श्रुत्वा जितं जरासन्धं नृपतेर्ध्यायतो हरिः अहोपायं तमेवाद्य उद्धवो यमुवाचः इति च टीकाः श्री विश्वनाथ च कृपादयोः कि आद्यो हरिः श्रीकृष्णः इत्येषाम् एकादशे तु तस्य श्रेष्ठत्वम् अत्वं च युगपदाः परम वृषभम् आद्यं कृष्ण शज्ञं न तु अस्मि चुन्नतै न चैदादित्वं तावत् अक्षरा अपेक्षन्तं किन्तु अनादिः न विद्यन्ते यदि यस्य तादृशं तापन्यां च कि एको वशिः सर्वगः कृष्णः इड्यः इत्युक्तो आहो कि नित्यो नित्यानां चेतन चेतनानाम् इति सूत्रेण कि यस्माद् एतादृश सतयाम् आदिस्तस्माद् सर्व कारण कारणं सर्वेषां कारणं मत् सृष्टा पुरुषस्तस्यापि कारणं तथा च दशमे अपि वर्तते कि देवकी वाक्यहं कि यस्यां सांसभागेन विस्पस्थेति अप्ययोद्भवाः भवन्ति किल विस्पास्त्वं त्वं स्थाध्ययं गतिं गताः तो अत्र अस्मिन् श्लोकायां टीकायां श्री विश्वनाथ चक्रपाद एव कथ्यते कि यस्यांशः पुरुषस्य अंशो यस्यांशः पुरुषस्य अंशो मया तस्या अंशा गुणस्तेषां भागेन परमाणु मात्र लेशेन विश्वोत्पत्त्यादयोः भवन्ति तम त्वां गतिम शरणं गतास्मि इत्येषा ब्रह्मस्तुतो कि नारायणो अंगम नरभूजलाजना तच्चापि सत्यम न तवैव माया तत्ते जलस्तम सजग तव सजग बपु किम मैं न दृष्टम भगवान तदैव कि नरात जानाति सत्वानि नरात जानाति सत्वानि नराणि इति विदुर बुधाः तस्य तान्ययनं पूर्वं तेन नारायणः स्मृतः इत्यनेन लक्षितो अपि च कि नारायणस्त्वं न हि सर्वदेयिना कि नारायणस्त्वांगं त्वं पुनरंगिव्यर्थः गीतासु एव कथ्यते कि विष्टव्यहमिदं कृष्णमेकांशेन स्थितो जगदिति तदेवं कृष्ण शब्दस्य योगैकार्थोऽपि साधितः ये च तत्तत् शब्देन कृष्णाभ्यां परमानंद मात्रं वाचयन्ति ते अपि ईश्वराद् आदि विशेषणेव तत्र स्वाभाविकीं शक्तिं मन्यते बोधयन्तः अहं बोधयामि हि कथयति अहं बोधयामि हि तस्मात् द्वितीयत्वेन सर्वकारण तस्मिन्
तस्मिन् तस्मात् द्वितीयतेन सर्वकारणत्वेन च वस्त्वन्तरशक्तयोर अपाययोर अगात तथा च श्रुतिः कथ्यते कि आनंद ब्रह्मेति को हेवान्यात् कः प्राण्यात् य आकाशः आनंदो न स्यात्। आनंदात् धीमानि भूतानि जायन्ते न तस्य कार्यं करणं च विद्यते न तत्समश्चाभ्यधिकस्य दृश्यते पराश शक्तिर विविधैव श्रियते स्वाभाविकी ज्ञान बल क्रिया च। ननु स्वमते योगवृत्तौ च सर्वाकर्षकः परम बृहत्व आनंद मात्रम कृष्ण इति अभिधानादि विग्रह एवं च इत्यभिगम्यते। आनंदस्य विग्रहान अवगमात् सत्यम किन्वयम् कि परमा पूर्व सिद्धो आनंद विग्रह इति। केन आनंद विग्रहति कि चतुर्मुख परमपिता ब्रह्म इदं कथ्यते कि सच्चिदानंद विग्रह इति सच्चिदानंद लक्षणो यो विग्रह तत्रूप इवेत्यर्थः। तथा च श्री दशमे ब्रह्मणस्तवे कि तयैव नित्य सुखवदतनावनन्ते इत्येव अत्र तापनी हयशीर्ष शीर्षयो अपि कि सच्चिदानंद रूपाय कृष्णाय क्लिष्टकारिणे इति च ब्रह्मांडे च अष्टोत्तर शतनाम स्तोत्रे कि नंद ब्रज जनानंदी सच्चिदानंद विग्रह एतद उक्तम भवति कि सत्यम खलव व्यभिचारित्वम उच्यते तत् रूपं च तस्य श्री दशम स्कंधे अपि श्री ब्रह्मवाक्य श्री ब्रह्मादि देव वाक्यायां कथ्यते कि सत्यव्रतम सत्य परम त्रिसत्यम सत्यम से योनि निहितम च सत्य सत्य से सत्यामृतम सत्य नेत्रम सत्यात्मकम त्वाम शरणम प्रपद्ये। तो अन्यत्र देवकी वाक्ये च अपि दृश्यते कि नष्टे लोके द्विपरार्धे अवसाने महाभूते स्वादि भूतम गतेषु व्यक्ते अव्यक्तम काल वेगेन याते भवान एकः शिष्यते शेष संज्ञः इति मृत्युर्व्यालभितः पलायन सर्वान् लोकान् निर्भयां नाध्यगच्छति केन इत्यादि एकोशो प्रथमम इत्यादि ब्रह्मण वाक्य है कि तद इदम ब्रह्मात् वयम शिष्यते इति च श्री गीतासु अपि ब्रह्मणो हि प्रतिष्ठाहम् कि यस्माद् क्षरमतीतो अहम अक्षरादपि च उत्तमः। अतो अस्मि लोके वेदे च प्रथितः पुरुषोत्तमः। एतान्यां तापन्येषु अपि कि जन्मा जराभ्यां भिन्नः स्थाणुरयम् अच्छेद्योऽयं यो असौ सूर्य तिष्ठति यो असौ गोषु तिष्ठति यो असौ गाः पालयति यो असौ गोपेषु तिष्ठति इत्यादि गोविंदात् आनंदात् तत्र च अपूर्वम शौर्यम इति शौरी यमुना तद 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 उभय देश वृंदावन इत्यर्थः अथ चिद रूपत्वं वर्ण्यते कि सप्रकाशयत्वेन परम प्रकाशत्वम
तत्च उक्तम सिद्ध समयेव एकस्तम आत्मा पुरुषः पुराणो इत्यादि स्वयं ज्योति इत्यादि यो ब्रह्मणा विदधाति पूर्वम यो ब्रह्मणा विदधाति पूर्वम यो ब्रह्म विद्याम तस्मै गाः पालयति स्मः कृष्णः स्मः गोविन्दः तम ही देवत्वम आत्मम वृत्ति प्रकाशम मुमुक्षेवम मुमुक्षेर्वे शरणम अनुव्रजेतः केन शरणम अनुव्रजेतः इति च न चक्षुता पश्यति रूपमस्य यमै वैष वृणुते तेन लभ्यस्तस्यैव आत्मा विवृणुते तनु स्वाम। अथ आनंद रूपत्व सर्वांगेन सर्वांशेन सर्व प्रकारेण निरुपाधि परम प्रेम आस्पादयत्वम तच्च दशम स्कंदे ब्रह्मणे ब्रह्म वाक्यायाम कि ब्रह्मन परोद्भवे कृष्णे इत्यादि प्रश्नोत्तरयोर व्यक्तम तथा चानुभूतम आनंदम अनु चानुभूतामान अनक दुंदुभीनाम विदितो असि भगवान साक्षात ईश्वरः प्रकृतेः परः केवलानुभवानंद स्वरूपम सर्व बुद्धिद्रुग एव च इति आनंदो ब्रह्मणो रूपम इति श्रुत्यंतरवत् तदेवं सच्चिदानंद विग्रह रूपत्वे सिद्धे विग्रह एवात्मा तथा आत्मैव विग्रहम इति सिद्धम केन ततो जीववत् देहित्वं तस्य तेनापि सिद्धान्तितमः यथोक्तम श्री सुखदेव गोस्वामी ने कि कृष्णम एनम अवेहित्वाम आत्मानम अखिलात्मनाम जगद्धितायो शो अप्यत्र देही भावाति मायया इति इति तथापि तस्य देही भवत लीलाः कृपा परावश एव्यर्थ मया दंभम कृपायांश इति विश्व प्रकाशः तदेवमस्य तथा तद्लक्षणं श्रीकृष्ण रूपत्वे सिद्धे चौभय लीलाभि निविष्टित्वेन क्वचित् वृष्णीन्द्रत्वं क्वचित् गोविंदत्वं च दृश्यते। अतः द्वादश श्रुतः कि श्रीकृष्ण कृष्ण सख विष्णु भाव निधृग्राजन्यः वंश दहनान् अपवर्ग वीर्यः गोविंद गोपवनिता ब्रजभृत्य गीतः तीर्थश्रव श्रवण मंगलम पाहि भृत्यान् इति तदेवं स्वाभिष्ट रूपलीला परिकर विशिष्टायां भगवान श्री गोविंद देवः स्वाराध्यत्वेन योजयन्ति गोविंद इति भावः। अथ अत्रैवम् अग्रे स्तोष्यते चिंतामणि प्रकर सद्म सुकल्प वृक्ष लक्षावृतेषु सुरभिर्विपालयन्तं लक्ष्मीं सहस्र संभ्रम सेव्यमानं गोविंदम आदि पुरुषम तमहं भजामि। एवं दशमे च श्री गोविंद अभिषेक आरंभे सुरभि वाक्यम च कि त्वं न इंद्रो जगत्पतेः इति अभिषेकान्ते गोविंद इति चाव्यधात है त्वं न इंद्रो जगत्पतेः
अभिषेकांत है गोविंद इति चाव्यधात इत्युक्त्वा तत् प्रकरणान्तः श्री शुक प्रार्थना क्रमेण प्रियान्न इंद्रो गवान इति गवाम गवाम सर्वाश्रयः त्वद् गवेन्द्रत्वेनैव सर्वेन्द्रिय सिद्धेः इति गवाः। गवेन्द्रः को अस्य गोविन्दः अस्य गोवेन्द्रः जह गाः पालयति गो मध्येषु तिष्ठति गोषु तिष्ठति गोप मध्येषु तिष्ठति तथा गवाम सर्वाश्रय तत् प्रकरणान्ते तत् गवेन्द्रत्वेन सर्वेन्द्रत्वं सिद्धेः न च इदं न्यूनं मंतव्यं न तथा ही गोसूक्तम कि गोभ्यो हो यज्ञाः प्रवर्तन्ते गोभ्यो हो देवाः समुत्थिताः गोभिर्वेदाः समुद्गीर्णाः षडङ्गस्तत् परिक्रमाः इति अस्तु। तावत् परम गोलकात् अवतीर्णानां तासां गोविन्द्रत्वम् इति हि तापनेषु च ब्रह्मणा तदीयम् एव स्वेन आराधितं प्रकाशितं कि गोविन्दं सच्चिदानंद विग्रहं शूर भुरुहलताशिनं तततं सततं च मरुद्गणो अयं तोषयामि इति तथैव श्री दशम स्कंधे अपि च तत्परिभाग्यम यह जन्म किमपि टव्याम यद गकुले अपि कतमांग्रजोभिषेकम् यद जीवितम तु भगवान मुकुंद तद्यापि यद पदरोज श्रुति मृग्यमेव इति तद भूरिभाग्यम यह जन्म किमपि टव्याम यद गकुले अपि केनपि तत्र श्री नंद नंदन त्वेनैव च तत् लभ्यते न च मथुरायाम लभ्यते न च द्वारिकायाम लभ्यते न त्र अन्यत्र लभ्यते केवल मात्रम बोलते हैं गोकुले च गोकुलानंद गोविंदः प्राप्त्यर्थम भवति तदेवं गोविंदादि शब्दस्य परम ऐश्वर्यमयस्य सर्वकर्तापि तेना अभिमताः तथा च उक्तम ईश्वरत्वम् केन कि परमेश्वरत्व अनुवाद पूर्वकम तत तद पर्यावसानतया गौतमीय तंत्रे अपि च श्रीमद साक्षर मंत्रार्थ कथेन कि गोपीति प्रकृतिम विद्यात् गोपीति प्रकृति विद्याद् जनस्तम समूहकः अनयोर आश्रयो व्याप्त्या कारणत्वेन च ईश्वरः अन्यत्र च कि सांद्रानंदम परम ज्योतिर वल्लभेन च कथ्यते अथवा गोपी प्रकृतिर्जनस्तस्य तत्तद मंगलम भवति केन केन अत्र यहागत्र गोकुले अपि अनयोर वल्लभो प्रोक्तम स्वामी कृष्णाख्यम ईश्वरम च कार्य करणयोर इस श्रुतिर्भेदेन गीयते है न अन्यत्र च गीयते गोविंदम परमानंदम पूर्ण ब्रह्म सनातन। सो अनेक जन्म सिद्धानां भक्तानां ब्रजवासिनां गोपीनां ते पतिरेव लभ्यते नंद नंदन इत्युक्त्वे त्रिलोक्यां नंदवर्धनः प्रकृतिं च मायख्यां जगत कारण शक्तिमित्यर्थः तत्व समूह का महादिरूपायो अनयोर आश्रयो सांद्रानंदम परम ज्योति ईश्वरो पल्लव शब्देन कथ्यते अपि च परंतु ईश्वरत्वे हेतु व्यात्वा कारणत्वेन चेति प्रकृति इति स्वरूपभूता मायातीत वैकुंठादो प्रकाशमानः महालक्ष्माख्या शक्तिरित्यर्थः अंश मंडलम संकर्षणादि त्रयम् अनेक जन्म सिद्धानां
अन्यत्र च बहूनि व्यतीतानि जन्मानि तव च अर्जुन इति च श्रीमद्भगवद्गीतायाः कि वचनात् अनभिज्ञात जन्म परंपरायां तात्पर्यं भवति। तदेवम् अत्र अपि कि नंद नंदनत्वेन अभिमतम श्री गर्गेण च उक्तम। क्यों उक्तम कि प्राग अयम वसुदेवस्य क्वचित् जातस्तवात्मजः इति। युक्तम च तद् आत्मजस्त्वम् आत्मजस्त्वम् हि तस्य श्री वसुदेवस्य अपि मनुष्य आविर्भूतत्वम् एव मतम् अशिशंस भागेन मम आनकदुन्दुभेः इति च कथ्यते। ब्रजेश्वरस्यापि हि ब्रजेश्वर कः नंद महाराजः ब्रजेश्वरः तस्यः पुत्रः नंदनंदनः तथासीद एव श्री भगवत प्रादुर्भावस्य पूर्व व्यवहित कालम व्याप्यम तथा तत्र सर्वत्र दर्शयते। केन दर्शयते केनपि कारणं भवति कि किंत्वात् आत्मनि तस्याविर्भावे सत्य अपि आत्मजत्वाय पितृभावमय शुद्ध महाप्रेमैव प्रयोजनात्। यथा ब्राह्मणः सकाशात् वराहदेवस्य आविर्भावे अपि ब्रह्मणे वराह देवे लोके च तत् अवगमनम अदर्शनात् तादृश शुद्ध प्रेम श्री ब्रजराज एव श्री वसुदेवे त्वयि ऐश्वर्य ज्ञान प्रतिबंधः इति साधुक्तं प्राग अयम वसुदेवस्य इति। अतः श्रीमद् साक्षर विनियोगे अपि तन्मय एव दृश्यते। अस्यापि अधुनापि संस्कृत सप्ताहे नैव संस्कृत भाषायाम् एकं दिवसं कथयते। न च मम समर्थः अपि च प्रयासं कृत्वा वञ्चाकल्पतरुभ्यश्च कृपा सिन्धुभ्येव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः।